चतुर्दश जगन्मयतां गतस्य पाताళमीश तव पादतलं वदन्ति पादोत्वदेशमपि देवरसातलं ते गुल्पद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमतो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जगनमम्बरमङ्गनाभिः वक्षस्य शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैः अन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वगन्ध छन्दांसि केशव गणास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेषविश्वरचना च कटाक्षमोर्षः कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे लोभद्रवे च भगवन् अधरोत्तरोष्टौ तारागणाश्च दशनाश्च मनःसदंष्ट्रा मायाविलासहसितं स्वसितं समीरो जिह्वाजलं वसनमेष शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुगरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्मैः देवमनःसुधांशुः अव्यक्तमेव हृदयाम्बुजम् अम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनं तु सन्ध्ये शेपप्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणा पदयोर्नगास्ते हस्त्युष्ट्रसैन्धवमुखा गमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहू चारूरुयुग्मचरणं करुणाम्बुधेते संसारचक्रम् अयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाट्यसरित्समुदयस्तरवच्चरो मजीयादिदं वपुर् अनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मभाजा कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।